श्रीमद् वाल्मीकि रामायणं युद्धकाण्डं द्विनवतितमः सर्गः। ततः पौलस्त्य सचिवाः श्रुत्वा चेन्द्रजितो वधम् आचक्षुरवज्ञाय दशग्रीवाय सत्वराः युद्धे हतो महाराज लक्ष्मणेन तवात्मजः विभीषण सहायेन मिषतां नो महाद्युतिः शूरशूरेण संगम्य संयुगेश्व पराजितः लक्ष्मणेन हतः शूरः पुत्रस्ते विबुधेन्द्रजित् गतस्य परमान् लोकान् शरैः संतर्प्य लक्ष्मणं सतं प्रतिभयं श्रुत्वा वधं पुत्रस्य दारुणं घोरमिन्द्रजितः संख्ये कष्मलं प्राविशन्महम् उपलभ्य चिरां संज्ञां राजा राक्षस पुंगव पुत्र शोकांकुलो दीनो विललापाकुलेन्द्रिय हा राक्षस चमूमुख्य मम वत्स महाबल द्वित्वेन्द्रं कथमद्य त्वं लक्ष्मणस्य वशं गतः ननु त्वमिष् मिषुभिः क्रुद्धो बिन्ध्याकालान्तकावपि मन्दरस्यापि शृङ्गाणि किं पुनर्लक्ष्मणं युधि अद्य वैव स्वतो राजा भूयो बहुमतो मम येनाद्य त्वं महाबाहो संयुक्तकालधर्मणा एष पन्ता सुयोधानां सर्वामरण मरणनेष्वपि यः कृते हन्यते भर्तुः स पुमान् स्वर्गमुत्मृच्छति अद्य देवगणा सर्वे लोकपाला महर्षयः हतमिन्द्रजितं दृष्ट्वा सुखं स्वप्स्यन्ति निर्भयाः अद्य लोकात् लोकास्त्रयः कृत्स्ना पृथिवी च सकानना एकेनेन्द्रजिता हीना शून्येन प्रतिभाति मे अद्य नैरुतकान्यानां शोष्याभ्यन्तःफुरेरवं करेऽनुसङ्गस्य यथा निनादं गिरिगह्वरे यौवराज्यं च लङ्कां च रक्षांसि च परन्तप मातरं मां च भार्याश्च क्व गतोऽसि विहाय नः मम नाम त्वया वीर गतस्य यमसाधनं प्रेतकार्याणि कार्याणि विपरीते हि वर्तसे सत्वं जीवसि सुग्रीवे लक्ष्मणेन च राघवे मम शल्य मनु अनुद्रुत्य क्व गतोऽसि विहाय नः एवमादिविलापार्थे रावणं राक्षसाधिपम् आविवेश महान् कोपः पुत्रव्यसनसम्भवः प्रकृत्या कोपनं ह्येनं पुत्रस्य पुनराधय दीतं सन्दीपयामासुर् धर्मेकमिव रश्मयः ललाटे भ्रुकुटीभिश्च सङ्गतभिर्व्यरोचत युगान्ते सह नक्रैस्तु महोर्मिभिरिवोदि विवोदतिः कोपाद्विजृम्भमानस्य वक्राद्वयक्तमिव ज्वलन् उत्पपातसधूमाग्नि वितृस्त्य वृत्रस्य वदनादिव उपपात मधुता मधुमाग्निर्वृत्रस्य वदनादिव सपुत्रवसन् सन्तप्तः शूरक्रोधवशं गतः समीक्ष्य रावणो बुद्ध्या वैदेह्यारोचयद्वधम् तस्य प्रकृत्या रक्ते च रक्ते क्रोधाग्निनापि च रावणस्य महाघोरे दीप्ते नेत्रे बभूवतुः घोरं प्रकृत्या रूपं ततस्य क्रोधाग्निमूर्छितं बभूव रूपं क्रुद्धस्य रुद्रस्यैव व्यवस्थितं तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नश्रुबिन्दवः दीपाभ्यामिव दीप्ताभ्याम्
दीप्ताभ्याम साक्षिष स्नेह बिन्दव दन्तान्विदशतस्तस्य श्रूयते दशनस्वन यन्त्रस्य कृष्यमाणस्य मत्नतो दानवैरिव कालाग्निरिव संक्रुद्धो याम्यां दिशमवैक्षत तस्यां तस्यां भयत्रस्त राक्षसासां विलिल्लिरे तमन्तकमिव क्रुद्धं चराचरचिकादिषुं वीक्षमानं दिशः सर्व राक्षसानोपचक्रमुः ततः परमसंक्रुद्धो रावणो राक्षसाधिपः अब्रवीत् राक्षसां मध्ये सन्तं मयिषुराघवे मया वर्षसहस्राणि चरित्वा परमं तप तेषु तेष्वकाशेषु स्वयंभूपरितोषितः तस्यैव तपसां व्युष्ट्या प्रसादा च स्वयंभुवः नासुरेभ्यो न देवेभ्यो भयं मम कदाचन कवचं ब्रह्म दत्तं मे यदादित्यसमप्रभं देवासुरविमर्देषु न छिन्नं वज्रमुष्टिभिः तेन मामद्य संयुक्तं रतस्तमिह संयुगे प्रतीयात्कोद्य मामाजौ साक्षादपि पुरन्दर यत्तादाभिप्रसन्नेन यशरं कार्मुकं महद् देवासुरविमर्देषु मम दन्तं स्वयंभुव अद्यतूर्यशतैर्भीमं धनुरुत्ताप्यतां मम रामलक्ष्मणयोरेव वधाय परमाहवे सपुत्रवधं संतप्तः क्रूरक्रोधवशं गतः समीक्ष्य रावणो बुद्ध्या सीतां हन्तुं व्यवस्यत प्रत्यवेक्ष्यतु तां राक्षः सुगोरो घोरदर्शनः दीनो दीनस्वरान् सर्वान् तानुवाच निशाचरान् मायया मम वत्सेन वञ्चनार्थं वनौकसां किञ्चिदेव हतं तत्र सीतेयमतिदर्शितं तदितं तत्यमेवाहं करिष्ये प्रियमात्मनः वैदेहीं नाशयिष्यामि क्षत्रबन्धुमनुव्रताम् इत्येव मुक्त्वा सचिवान् खड्गमाशु परामृशात् उप्लुत्य गुणसम्पन्नं विमलाम्बरवर्चसं निष्पपातसवेगेन सभार्यः सचिवैर्वृतः रावणः पुत्रशोकेन मृषमाकुलचेतनः संक्रुद्ध खड्गमादाय सहसा यत्र मैथिली व्रजन्तं राक्षसं प्रेक्ष्य सिंहनादं विचुक्रुषुः ऊचुश्चान्योन्य मालिङ्ग्य संक्रुद्धं प्रेक्ष्य राक्षसम् अद्यैनं तावुभौ दृष्ट्वा भ्रातरौ प्रत्यतिष्यत लोकपाला हि चत्वारः क्रुद्धेनानेन निर्जिताः भावशत्रवश्चान्ये संयुगेष्वभिपातिताः त्रिषु लोकेषु रत्नानि भुङ्क्ते आहृत्य रावणः विक्रमे च बले चैव नास्त्यस्य सदृशो भुवि तेषां सञ्जल्पमानानाम् अशोकवनिकां गताम् अभिदुद्राव वैदेहीं रावणक्रोधमूर्छितः वार्यमानसु संक्रुद्धः सुहृद्भिर्हितबुद्धिभिः अभ्यदावत संक्रुद्धः स्वेग्रहो रोहिणीमिव मैथिली रक्ष्यमाणा तु राक्षसीभिर् अनिन्दिता ददर्श राक्षसं क्रुद्धं निस्त्रिंशरशवरधारिणं तं निशम्य सनिन्द्रस्त्रिंशं व्यतिता जनकात्मजा निर्वायमाणं बहुशः सुहृद्भिर् वर्तिनं सीता दुःखसमाविष्टा विलपन्तीदमब्रवीत् यतायं मामभिः
क्रुद्धः समभिद्रवति स्वयं वदिष्यति सनातां माम् अनाथामिव दुर्मतिः बहुशश्चोदयामास भर्तारं मामनुव्रतां भार्या मम भवस्त्वेदि प्रत्याख्यातो ध्रुवं मया सोऽयं मामनुपस्थाने व्यक्तं नैरश्यमागतः क्रोधमोहसमाविष्टो व्यक्तं मां हन्तुमुद्यतः अथवा तौ नरव्याघ्रौ भ्रातरौ रामलक्ष्मणौ मन्निमित्तमनार्येण समरेध्य निपातितौ भैरवो हि महानादो राक्षसानां श्रुतो मया बहूनामिह हृष्टानां तथा विक्रोशतां प्रियम् अहो चिद्वन्निमित्तोऽयं विनाशो राजपुत्रयोः अथवा पुत्रशोकेन अहत्वा रामलक्ष्मणौ विदयिष्यति मां रौद्रो राक्षसः पापनिश्चयः हनुमतस्तु तद्वाक्यं न कृतं क्षुद्रया मया यद्यहं तस्य पृष्ठेन तदायासमनिर्जिता नाद्यै मनुशोचेयं भर्तुरङ्कगता सति मन्ये तु हृदयं तस्य कौसल्याया फलिष्यति एकपुत्राय यदा पुत्रं विनष्टं श्रोष्यते युधि सा हि जन्म च बाल्यं च यौवनं च महात्मनः धर्मकार्याणि रूपं च रुदति संस्मरिष्यति निराशा निहते पुत्रे दत्त्वा श्वाद्वमचेतनाम् शाधमचेतना अग्निमावेक्ष्यते नूनम् अपोवापि प्रवेक्ष्यति दिगस्तु कुब्जामसति मन्तरां पापनिश्चयां यन्निमित्तम् इमं शोकं कौसल्या प्रतिपत्स्यते इत्येवं मैथिलीं दृष्ट्वा विलपन्तीं तपस्विनीं रोहिणीमिव चन्द्रेण विना ग्रहवशं गताम् एतस्मिन्नन्तरे तस्य अमात्यशीलवान् शुभिः सुपार्श्वो नाम मेधावी रावणं रक्षसाम्बरम् निवार्यमाण सचिवैरिदं वचनमब्रवीत् कथं नाम दशग्रीव साक्षाद्वै श्रवणानुज हन्तुमिच्छसि वै देहीं क्रोधाधर्ममपास्य च वेदविद्याव्रत स्नातः स्वकर्म निरतस्तथा स्त्रियः कस्मात् वदं वीर मन्यसे राक्षसेश्वर मैथिलीं रूपसम्पन्नां प्रत्यवेक्षस्व पार्थिव तस्मिन्नेव सहास्माभिराहवे क्रोधमुत्सृज अभ्युत्थानं त्वमद्यैव कृष्णपक्षचतुर्दशी कृत्वा निर्याह्यमावास्यां विजयाय बलैर्वृतः शूरो धीमान्रति खड्गी रथप्रवरमास्थितः हत्वा दाशरथिं भीमं भवान् प्राप्स्यसि मैथिलीम् तद्दुरात्मा सुहृदा निवेदितं वचः सुधर्म्य प्रतिगृह्य रावणः गृहं जहामात ततश्च वीर्यवान् पुनः सभां च प्रययौ सुहृद्भ्यः सुहृद्भृतः इत्याश्रे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये युद्धकाण्डे द्विनवतितमः सर्गः।